श्री हनुमान रक्षा स्तोत्र प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचंद्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कंधौ महाबली पातु भुजौ संकटमोचनः करौ विश्वंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरु पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्रीं बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचंद्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कंधौ महाबली पातु भुजौ संकटमोचनः करौ विश्वंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरु पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्रीं बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं
ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ संकटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेत् स दीर्घायु सुखी पुत्रीं बलवान् बुद्धिमान् भवेत् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ संकटमोचनः करौ विश्वम्भरः पातु
हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरो पुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्रीं बलवान् बुद्धिमान् भवेत् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणको दण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ संकटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरो पुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्रीं बलवान् बुद्धिमान् भवेत् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणको दण्डं
हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ संकटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरो पुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् सदीर्घायु सुखी पुत्रीं बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणको दण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ संकटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरो पुच्छ बलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् सदीर्घायु सुखी पुत्रीं
बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणको दण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ संकटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेत् सदीर्घायु सुखी पुत्रीं बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणको दण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिं मुखाम्भोजं हरिं भजे प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः
स्कंधौ महाबली पातु भुजौ संकटमोचनः करौ विश्वंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरु पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेत् सदीर्घायुसुखी पुत्रीं बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छं दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामिमां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कंधौ महाबली पातु भुजौ संकटमोचनः करौ विश्वंभरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरु पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेत् सदीर्घायुसुखी पुत्रीं बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाञ्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशं मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं
वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणको दण्ड हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वय संशोभि मुखाम्भोजं हरिं भजे।